శ్రీ గురు శ్రీ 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 అప్పాస్వామి వారు లోక కళ్యాణార్థమై తలపెట్టిన మహాసంకల్పమే అతిరుద్ర పారాయణ దీక్ష. ఈ దీక్షలో భాగంగా శ్రీ గురువులు మన భారతదేశంలో ఉన్నటువంటి 11 మహాశివక్షేత్రాలు అనగా గోకర్ణం, శ్రీ జాగేశ్వరం, కాశీ, శ్రీశైలం, శ్రీకాళహస్తి, తిరువన్నామలై, జంబుకేశ్వరం, చిదంబరం, కాంచి, మధ్యార్జునం, పాదార్జునం ఈ మహాశివక్షేత్రాలలో వారే స్వయముగా ఒక్కో శివక్షేత్రములో 26 రోజుల పాటు ఉండి మహారుద్ర పారాయణం చేసెదరు. 11 శివక్షేత్రాలలో 11 మహారుద్ర పారాయణములు అనగా ఒక అతిరుద్ర పారాయణము. ఈ దీక్షలో భాగంగానే వారు ప్రప్రథమంగా సాక్షాత్తు భూకైలాస క్షేత్రముగా పేరుగాంచిన శ్రీ మహాగణపతిచే ప్రతిష్ఠింపబడిన ఆత్మలింగ క్షేత్రమైనటువంటి శ్రీ గోకర్ణ క్షేత్రములో మార్చి 24వ తారీఖున దీక్ష ప్రారంభము చేసి ఏప్రిల్ 17, 2024వ తారీఖు దీక్ష పూర్తి చేసేది. అటువంటి శ్రీ భూకైలాస క్షేత్రము, ముక్తి క్షేత్రము మరియు సాక్షాత్తు శ్రీ మహాగణపతి స్వామి వారిచే ప్రతిష్ఠించబడిన ఆత్మలింగ క్షేత్రమైనటువంటి శ్రీ తామరగౌరీ సమేత శ్రీ మహాబలేశ్వర క్షేత్ర ప్రాంగణములో శ్రీ గురువులు మొదలు శ్రీ గోకర్ణ మహాగణపతి స్వామి వారికి మహా అభిషేక పూజ గావించి ఈ అతిరుద్ర దీక్ష ప్రారంభం చేసింది. व्याघ्रधर्मोत्तरीयञ्जवरेण्यमभयप्रदम् कमण्डलवक्षसोत्थानाधारिणम् शूलपाणिनम् ज्वलन्तम् पिङ्गलजटाशिखामद्योतधारिणम् वृषस्कन्धसमारोढम् उमादेहार्थधारिणम् अमृतेनाप्लुतम् शान्तम् दिव्यभोगसमन्वितम् दिग्देवता समायुक्तम् सुरासुरनमस्कृतम् नित्यम् च शाश्वतम् शुद्धम् ध्रुवमक्षरमव्ययम् सर्वव्यापिनमीशानम् रुद्रम् वै विश्वरूपिणम् एवम् ध्यात्वा द्विजः सम्यक् ततो यजनमारभेत् अथातो रुद्रस्नानार्चनाभिषेकविधिम् व्याख्यास्यामः। आदितयेव तीर्थे स्नात्वा उदेत्य शुचिः रजतो ब्रह्मचारी शुक्रवासा देवाभिमुखस्थित्वा आत्मनि देवता स्थापयेत्। प्रजनने ब्रह्मा तिष्ठतु, पादयोर्विष्णुस्तिष्ठतु, हस्तयोर्हरस्तिष्ठतु, बाह्वोरिन्द्रस्तिष्ठतु, जठरे अग्निस्तिष्ठतु, हृदये शिवस्तिष्ठतु, कण्ठे वसवस्तिष्ठन्तु, वक्त्रे सरस्वती तिष्ठतु, नासिकयोर्वायुस्तिष्ठतु, नयनयोस्कन्धादित्यो तिष्ठेताम्, कर्णयोरश्विनौ तिष्ठेताम्, ललाटे रुद्रास्तिष्ठन्तु, मूर्ध्नादित्यास्तिष्ठन्तु, शिरसि महादेवस्तिष्ठतु, शिखायाम् वामदेवस्तिष्ठतु, पृष्ठे पिनाकी तिष्ठतु, पुरतः शूली तिष्ठतु, पार्श्वयो शिवाशङ्करो तिष्ठेताम्, सर्वतो वायुस्तिष्ठतु, ततो बहिः सर्वतोऽग्निज्वालामाला परिवृतस्तिष्ठतु, सर्वेष्वङ्गेषु सर्वा देवता यथास्थानम् तिष्ठन्तु, मागुम् रक्षन्तु। ॐ अग्निर्मे वाचिश्रितः वाहृदये हृदयम् मयि अहममृते अमृतम् ब्रह्मणि वायुर्मे प्राणे श्रितः प्राणो हृदये हृदयम्। महापुरुषस्य विष्णुराज्ञा भगवतमानस्य अद्यब्रह्मणा दिव्यकार्ये श्रीहरिश्चतवराकल्पे वैवस्वतमन्वन्तरे कलियुगे प्रथमपादे जम्बुद्वीपे भरतकण्ठे भरतवर्षे महामेरो दक्षिणपादे श्रीमद्गोदावर्यादक्षिणतीरे शालिवांशति बौद्धावतारे गोकर्णमण्डले सौराष्ट्रदेशे भास्करक्षेत्रे ततश्शृङ्गपर्वतोपान्ते 33कोटिदेवतासंघौ अस्मिन् वर्तमानकालयारिके शोभननामसंवत्सरस्य उत्तरायणे
फाल्गुनमासे शिशिरऋतु पौर्णिम्यां ततो भानुवासरं स्वयम् एवं ब्रह्मणि आहो मेदेतसि श्रिताः धेतो हृदये हृदयं मयि अहममृते अमृतं ब्रह्मणि पृथिवी मे शरीरे श्रिताः शरीरगुं हृदये हृदयं मयि अहममृते अमृतं ब्रह्मणि वनस्पतयो मे लोमसुश्रिताः लोमानि हृदये हृदयं मयि अहममृते अमृतं ब्रह्मणि इन्द्रो मे बले श्रितः बलगुं हृदये हृदयं मयि अहममृते अमृतं ब्रह्मणि पर्जन्यो मे मूर्ध्नि श्रितः मूर्धा हृदये हृदयं मयि अहममृते अमृतं ब्रह्मणि ईशानो मे मन्यो श्रितः मन्युर्हृदये हृदयं मयि अहममृते अमृतं ब्रह्मणि आत्मा मनात्मनि श्रितः आत्मा हृदये हृदयं मयि अहममृते अमृतं ब्रह्मणि पुनर्महात्मा पुनरायुरागात् पुनरुत्थानः पुनरागोतमागात् वैश्वानरो रश्मिभिर्वावृधानः अन्तस्तिष्ठत्वमृतस्य गोपाः ॐ अस्य श्रीरुद्राध्याय प्रश्न అలా ప్రతిరోజు ఉదయము మరియు సాయంకాలము శ్రీ గురువులు శ్రీ మహారుద్ర పారాయణ సంఖ్యను ఏప్రిల్ 17వ తారీఖున సంఖ్య పూర్తి చేసి ఏప్రిల్ 18వ తారీఖున శ్రీ మహాబలేశ్వరునకు విశేష ద్రవ్యాలతో రుద్రాభిషేకమును చేసుకొని భగవతే రుద్రాయ ఓం నమస్తే రుద్రమణ్యవహుతో తయిషవే నమః నమస్తే అస్తు ధన్వనే బాహుభ్యాముదతే నమః या तयुषः शिवतमा शिवं बभूवते धनुः शिवा शव्याया तपदया नो रुद्रमृडया या ते रुद्रशिवा तनोरघोरापापकाशिनी तया नस्तनुवाषण्डमया गिरिषन्दाभिजाकशीः यामिषं गिरिषण्डहस्ते बिभर्षस्तवे शिवाङ्गिरिग्रताङ्गुरुमाहिवं चेः पुरुषं जगते शिवेन वचसात्भागिरिसाच्छावदामसि यथा नः सर्वमिज्जगतयक्ष्मगं सुमहासे अध्यवोददधिवक्ता प्रथमो देवाभिषगे अहेगश्च सर्वाण्यम्भयन् सर्वास्तयानुधान्यः असौ यस्ताम्रो अर्णवुदमभ्रस्वमङ्गलः ये चेमागं रुद्राभितो दिक्षुश्रिता सहस्रशो वै साकुम्भेन जीमहे असौ योपसर्पतिनीलग्रीवो विलोहितः उदैनं गोपादृशन्नदृशन्नदहार्यः उदैनं विश्वाभूतानि सदृष्टो मृडयादिनः नमो अस्तु नीलग्रीवाय सहस्राक्षाय मेढुके अथो ये अस्य सत्त्वानोहन्येभ्यो करन्नमः प्रमलमञ्जधन्वनस्तमुभयोराग्नियोज्याम् याश्च ते हस्तैषवः पराता भगवोपप अवतत्यधनुस्त्वगुं सहस्राक्षसते सुधे विशेद्यशल्यानां मुखा शिवो नः सुमना भव विद्यन्धनकपद्मिनो विशल्यो मानवागुम्भुत अनेशन्नशेषव आभुरस्य निषङ्गतिः या ते हेतर्मे धक्तमहस्ते बभूवते धनुः तयास्मान् विश्वतस्त्वमयक्ष्मया परिभुजा नमस्ते अस्त्वायुधायानातदाय धृष्णवे उभाभ्यामुदते नमो बाहुभ्यान्तपधन्वने परिते धन्वनो हेतिरस्मान् प्रणक्तु विश्वतः अथो यदि श्रुतिस्तवारे अस्मन्निधे हितम् न
नमस्तेऽस्तु भगवन् विश्वेश्वराय महादेवाय त्र्यम्बकाय त्रिपुरान्तकाय त्रिकाग्निकालाय कालाग्निरुद्राय नीलकण्ठाय मृत्युञ्जयाय सर्वेश्वराय सदाशिवाय श्रीमन्महादेवाय नमः। नमो हिरण्यवाहवे सेनान्ये दिशाञ्चपतये नमो नमो वृक्षेभ्यो हरिकेशेभ्यः पशूनां पतये नमो नमः सस्मिञ्जनाय द्विषीमते पशीनां पतये नमो नमो वक्रुराय विव्याधिनेन्नानां पतये नमो नमो हरिकेशायोपवीतिने पुष्टानां पतये नमो नमो भवस्य हेत्ये जगतां पतये नमो नमो रुद्राय तथा विनेक्षेत्राणां पतये नमो नमः सूताय हन्याय वनानां पतये नमो नमो रोहिताय स्थपतये वृक्षाणां पतये नमो नमो मन्त्रिणे वाणिजाय कक्षाणां पतये नमो नमो भुवन्तये वारिवस्कृताय औषधीनां पतये नमो नमः पुष्टेर्घोषाय क्रन्दय देवत्येनां पतये नमो नमः कृत्स्नवेदाय धावते सत्त्वनां पतये नमः नमः सहमानाय निर्व्याधिनः व्याधिनीनां पतये नमो नमः खगुभाय निषङ्गिने स्थेनानां पतये नमो తదుపరి ఆలయ ప్రాంగణములో ఎంతో మహిమాన్వితమైనటువంటి అచ్ఛిద్ర అశ్వమేధ పన్న పారాయణమును దంపతీ సమేతముగా ప్రదక్షిణ పూర్వకముగా పూర్తి చేసి महागणपतये नमः निर्विघ्नगुरुः इति सम्प्राप्य ॐ विष्णोराज्ञा प्रवर्तमानस्य अग्रब्रह्मणः द्वितीयपरावने श्रीहरेः वेदवराकृते वैवस्वतमन्वन्तरे कलियुगे प्रथमपादे जम्बूद्वीपपार्श्वे श्रीमन्मदाय बन्धावतारे गोकर्णमण्डले सौराष्ट्रदेशे भास्करक्षेत्रे शतशृङ्गपर्वतस्य उपान्ते त्रयस्त्रिंशत् महाबलेश्वर देवतासन्निधौ अस्मिन् वर्तमानकालव्यवहारिके क्रोधीनाम संवत्सरस्य उत्तरायणे वसन्तऋतौ चैत्रमासे शुक्लपक्षे अद्य दशम्यां तिथौ वासरस्तु अद्य बृहस्पतिवासरयुक्तायाम् एवं गुणविशेषणविशिष्टायां पुण्यायां पुण्यकाले महापुण्येषु बद्धौ यजमानस्य अस्य संस्थायां स्थितानां जनानाम् आसेत् हिमाचलपर्यन्त जनानां सह क्षेमस्थैर्यवीर्यविजय शुभाभय आयुरानन्द आरोग्य ऐश्वर्याभिवृद्ध्यर्थं धर्माविरोधेन सकलचिन्तितमनोरथावाप्त्यर्थं पीठे आगमिक भक्तजनानां सह ज्ञानवैराग्यसाम्राज्यप्राप्त्यर्थं शिवपादयोः अचञ्चलभक्तिप्राप्त्यर्थं महाबलेश्वरप्रीत्यर्थं महारुद्रानुष्ठान सम्पूर्णताफलप्राप्त्यर्थं यजुर्वेदे स्थिततैत्तरीयशाखायां ब्राह्मण भागे अच्छिद्र अश्वमेध पारायणाख्यं कर्म करिष्ये प्रदक्षिणपूर्वक गुरोः सह प्रदक्षिणपूर्वक पारायणाख्यं कर्म करिष्ये। एकैक पारायण परिपूर्णये अच्छिद्र अश्वमेध पारायण सहित प्रदक्षिणाख्यं कर्म करिष्ये। करं विष्णुं शशिवर्णं चतुर्भुजं प्रसन्नवदनं ध्यायेत् सर्वविघ्नोपशान्तये। सर्वान् वा एषोऽग्नौ कामान् प्रवेशयति योऽग्निनन्वाधाय व्रतमुपैति स यदनिष्ट्वा प्रयायात् अकामप्रीता एनं कामानानुप्रयायोः अतेजा अवीर्यः स्यात् स जुहुयात् तुभ्यन्ता अङ्गिरस्तम विश्वाः सुक्षितयः पृथक् अग्ने कामायजेमिर इति कामानेवास्मिन् दधाति कामप्रीता एनं कामाननुप्रयान्ति तेजस्वी वीर्यावान् भवति सन्ततिर्वा एषा यज्ञस्य योऽग्निनन्वाधाय व्रतमुपैति स यदुद्वायति विच्छित्तिरेवास्य सा तं प्राञ्चमुद्धृत्य
मनसोपतिष्ठेत मनो वै प्रजापतिः प्राजापत्यो यज्ञः मनसैव यज्ञगुम् सन्तनोति भूरित्याह भूतो वै प्रजापतिः भूतिमेवोपैति इवा एष इन्द्रियेण वीर्येणर्ध्यते यस्याहिताग्नेरग्निरपक्षायति यावच्छम्यया प्रविध्येत् यदि तावदपक्षायेत् तगुम् संहरेत् इदन्त एकम् पर उत एकम् तृतीयेन ज्योतिषा संविशस्व संवेशनस्तनुवै चारुरेधि प्रिये देवानाम् परमे जनित्र इति ब्रह्मणैवैनगुम् संहरति सैव ततः प्रायश्चित्तिः यदि परस्तरामपक्षायेत् अनुप्रयायावस्येत् सो एव ततः प्रायश्चित्तिः ओषधीर्वा एतस्य पशून्वयः प्रविशति यस्य हविषे वत्सा अपाकृताधयन्ति तान् यद्दुह्यात् यातयाम्ना हविषा यजेत यन्न दुह्यात् यज्ञपरुरन्तरियात् वायव्याञ्यवागोन्निर्वपेत् वायुर्वै पयसः प्रदापयिता स एवास्मै पयः प्रदापयति पयो वा ओषधयः पयः पयः पयसैवास्मै पयो वरुन्धे अथोत्तरस्मै हविषे वत्सा नपाकुर्यात् सैव ततः प्रायश्चित्तिः अन्यतरान् वा एष देव सोमराजन् प्रियाण्यङ्गानि स्वधिता परोगुंषि तत्सन्धत्स्वाद्येनोतवर्धयस्व अनागसो अधमित्सङ्क्षयेम यत्ते ग्रावा बाहुच्युतो अचुच्यवोः नरो यत्ते दुदुहर्दक्षिणेन तत्त आप्यायताम् तत्ते निष्ट्यायताम् देव सोम यत्ते त्वचम् विभिदुर्यच्च योनिम् यदा स्थानात् प्रच्युतो वेन सिक्मना त्वया सत्सोमगुप्तमस्तु नः सा नः सन्धासत्परमे व्योमन् अहाच्छरीरम् वयसा समेत्य अन्योन्यो भवति वर्णो अस्य तस्मिन् वयमुपहूतास्तव स्मः आनो भज सदसि विश्वरूपे वृचक्षाः सोम उदशुश्रुगस्तु मानो विहासेद्गिर आवृणानः अनागास्तनुवो वावृधानः आनो रूपम् वहतु जायमानः उपक्षरन्ति जुह्वाघृतेन प्रियाण्यङ्गानि तव वर्धयन्तीः तस्मै ते सोमनम इद्वषट्च उपमाराजान् सुकृतेः पयस्व सम्प्राणापानाभ्यागम् समुचक्षुषा त्वम् चक्षुश्रात्रेण गच्छस्व सोमराजन् यत्त आस्थितगम् शमुतत्ते अस्तु जानीतान्नः सङ्गमने पथेनाम् ఏతం జానేతాన్. అనంతరము బ్రాహ్మణ సంతర్పణతో దీక్ష పూర్తి గావించింది. పితరం మోదమాతరం ప్రియామానస్తనవో రుద్రరీర్యః మానస్తోకేతనయే మాన ఆయుషమానో ఘోషమానో అశ్వేతిరీర్యః వీరాన్మానో రుద్రభావితో బధేర ఇష్మంతో నమసా విధేమతే ఆరాధ్యే గోర్ధముతపూరుషఘ్నే క్షయత్తీరాయ సున్నమస్మేతే అస్తు రక్షాజనో అధిజదేవ ప్రోహ్యదాజనః శర్మ యచ్చద్వివర్హా సుహిశ్రుతంగద్ధసదయ్యమానం మృగన్న భీమముపహద్నముగ్రం మృడాచరిత్రే రుద్రస్తమానో అన్యంతే అస్మన్నివమంతు సేనాః పరిణో రుద్రస్య హేతుర్వృణక్తు పరిద్వేషస్య దుర్మతిరథాయోః అవస్థినామఘవద్భ్యస్తనుశ్రమేభ్యస్తోపాయతనయాయ మృడయ మీహృష్టమశివతమశివో నः సుమనా భవ పరమే వృక్షాయుధం నిధాయ కృత్యం వదాన ఆచర పినాకం విప్రదాని విలోహిత నమస్తే అస్తు భగవః యాస్తే సహస్రకుంభేదయోన్యమస్మన్నివపन्तు తాః సహస్రాణి సహస్రధా బాహవోస్తవహేతయః తాసామీశానో భగవత్పరాజీనాముఖాకృతి సహస్రాణి సహస్రశో యే రుద్రా
भूम्या तेषागुं सहस्रयोजने वदन्वानि तन्मसि अस्मिन् महत्यर्नवेन्ददिक्षे भवाधि नीलग्रीवाशिदिगन्धाः सर्वादः क्षमाजलाः नीलग्रीवाशिदिगन्धादिवगुं रुद्रा उपस्थिताः ये वृक्षेषु तस्मिञ्जना नीलग्रीवाविरोहिताः ये भूतानामधिपतयो विशिखासक्तपद्मिनः ये अन्येषु विविध्यन्ति पात्रेषु पिबतो जनान् ये पथाम्पतिरक्षय ऐलभृधायौयुधः ये तीर्थानि प्रचलन्ति श्रुताबन्धानि सङ्गिनः यदेताबन्धस्थभूयागुंसस्तदिशो रुद्राविधस्थिरे तेषागुं सहस्रयोजने वदन्वानि तन्मसि नमो रुद्रेभ्यो ये पृथिव्यान्येऽन्तरिक्षे ये दिविजे दामन्नं वातो वर्णमिषमस्तेभ्यो दश प्राचे दश दक्षिणा दश प्रदीपेतगोजे चेतसोद्भास्तेभ्यो नमस्ते नामृणयन्तु तेजं दुष्मोनिष्ठनोत्रेष्टिदं वोडम्भे ददामि प्रियम्बके यदामहे सुगन्धिं पुष्टिवर्धनम् उर्वारुकमिव बन्धनान् मृत्योर्मुक्षीयमावृतात् यो रुद्रो अग्नौ यो अप्सुयवोषधीश यो रुद्रो विश्वाभुवनाविवेश तस्मै रुद्राय नमोऽस्तु नमोऽस्तु यस्विषस्सु धन्वायो विश्वस्य क्षेति भेजस्य इक्ष्वामहेतो मनसाय रुद्रन्नमो प्रत्येवमसुरन्दुरस्य अयं मे हस्तो भगवान् अयं मे भगवत्तरः अयं मे विश्वभेदयोजगुं शिवाभिमर्जनः एते सहस्रमयुतं पाशामृत्यो मध्याय हन्तवे प्राण्यज्ञस्य मायया सर्वानवयजामहे मृत्यवे स्वाहा मृत्यवे स्वाहा ॐ नमो भगवते रुद्राय विष्णवे मृत्युर्मे पाहि प्राणानां ग्रन्थिरसि रुद्रो मा विश्वान्तकः तेनान्येनाप्यायस्व ॐ शान्तिः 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 अग्ना विष्णो सजोषसे मामद्धन्तु वाङ्गिरः युम्ने वाजेभिरागतम् वाजश्च मे प्रथमश्च मे प्रयतिश्च मे प्रसिद्धिश्च मे धेयश्च मे क्रतुश्च मे स्वरश्च मे श्लोकश्च मे श्रावश्च मे श्रुतिश्च मे ज्योतिश्च मे सुरश्च मे प्राणश्च मे पाणश्च मे ज्ञानश्च मे सुश्च मे चित्तं च महादीनं च मे मञ्च मे वाक्च मे मनश्च मे चक्षुश्च मे श्रोत्रं च मे दक्षश्च मे बलं च महोदश्च मे सहस्रम आयुश्च मे जलातम आत्मा च मे धनुश्च मे शर्म च मे वर्म च मे गानि च मे स्थानि च मे परोगंसि च मे शरीरानि च मे ज्येष्ठं च महाधिपत्यं च मे मन्यश्च मे भामश्च मे वश्च मे भश्च मे ఈ దీక్షా సంకల్పము సామాన్యమైనటువంటిది కాదు, ఎంతో కష్టసాధ్యమైనటువంటిది. ఇటువంటి మహాసంకల్పాలు కేవలం శివానుగ్రహమును సంపూర్ణముగా పొందిన వారే పూర్తి చేయగలరు. అంతటి దైవానుగ్రహమును పొందినవారు కనుకనే మన శ్రీ గురువులు ఇటువంటి సంకల్పమును పూర్తి చేయగలుగుతున్నారు. వారిని దర్శించటము మనకు మహాభాగ్యం. జై బోలో శ్రీ అప్పా స్వామి మహారాజ్ కీ జై. తగదోం తగదోం తగగుదిగు
జగదోం తజగదోం తదగుదిగు జగదోం తకిటదోం తగదగిటదోం దిగుదగిట దిగిటదోం జగదోం తజగదోం తదగుదిగు జగదోం తజగదోం తదగుదిగు జగదోం తకిటదోం